बृहस्पतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स्वयेष रुद्रो देवता अग्निक्रतुजरमायामिष्टकायागुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवेद दर्शपूर्णमासात्मने तर्जनेभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च विरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचायहम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने हस्ताय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः ध्यानम् आपातालनभस्तरान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोदाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्याये दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डम् व्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालास्तबद्धाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासुरयतमूषशाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रलोकप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवभूतो वैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामपदे नमः। या तयुषः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यातभदया न रुद्रमृडया या ते रुद्रशिवा धनुर्घोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्वदाम् कुरुमाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वागिरिशाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्याभिषक् अहेवश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्रो अरुणवत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दीक्षुश्रिताः सहस्रशो वैशाखम् हेरयीमहे असंयाभसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करम् नमः प्रपञ्चधन्वनस्त्वमभयोरार्तियोजाम् याश्च देहस्तैहवः पराता भगवो बपा अवदत्यधनुष्वम् सहस्राक्षसते शुधे
निशीयशय्यानां मुखा शिवो नः सुमना भव विज्यन्धनः कपद्दिनो विषय्यो मानवागुम्भुता अनेशन्धस्येषव आहुरस्य निषङ्गधिः याते हेतिर्मेढुष्कमहस्ते बभूवते धनुः तयास्मानुष्टतस्त्वमयक्ष्मया परिभुजा नमस्ते अश्वायुधायानागताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां नवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्युभिश्वतः अघोययुधिष्ठभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्कुञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो भवस्येत्यैरतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो भन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वार्यवस्तुताय औषधीनां पतये नमो नम उच्चैर्भोगाय कन्दयते पत्तीनां पतये नमो नमः कृत्स्रवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिन व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन युषिवते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निजेतवे परिचरायारण्यानां पतये नमो नमः श्रुकामिभ्यो युधागुंसभ्यो विष्णदां पतये नमो नमो शिवभ्यो नक्तञ्जलभ्यप्रकुञ्चानां पतये नमो नम उष्णीषिणे गिरिजराय कुञ्चानां पतये नमो नमः युष्मभ्यो धन्वामिभ्यश्च वो नमो नमः आदन्वाणेभ्यः प्रतितधानेभ्यश्च वो नमो नमः आयक्षभ्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आशीरेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभावतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपरिभ्यश्च वो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यश्च कुम्भकेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यस्त्वङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निधारेभ्यश्च वो नमो नमः ईशकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्चरेभ्यश्च वो नमो नमः स्वभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिबिकण्ठाय च नमः कवर्धिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिभिष्टाय च नमो मेघुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे
जिगाय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय च वस्त्रण्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्भर्याय च खल्याय च नमः श्रोत्याय च वधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च सुरधाय च नमः शूराय चामभिन्नते च नमो हर्मिले च वरोधिले च नमो बिल्मिले च कवचिले च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो धूताय च प्रहिताय च नमो निषङ्गिले च सुधिमते च नमस्तीक्ष्णे सुवेदाद्भिरे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पक्षाय च नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नार्याय च वैशन्ताय च नमः कूप्याय च भक्ष्याय च नमो वर्ष्याय च भर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तीक्षाय च कूर्याय च नमः कार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः शिष्याय च धेन्याय च नमः शिखत्याय च प्रवाह्याय च रमयेण्याय च प्रवत्स्याय च नमः कृगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो